Namaste devotees. Today it is the auspicious day of Jyeshta Krishna Pradosha. This Pradosha has come in Dhruva Yoga. Hence, let's listen to a very powerful mantra of Lord Shiva. By listening to this powerful mantra with devotion for complete 108 times each today in the morning and evening, deep emotional stability will be obtained, immense patience and financial prosperity will be obtained, along with longevity and health. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Namah Shivaya. मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि
मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि
मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि
मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि
मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि
मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि
मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि मन्दाग्रणीरहं तव मयि करुणां घटयितुं विभो नालम् आकृष्टुं तान्तु बलादलमिह मद्दैन्यमिति समाश्वसिमि